रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे धृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा ह्येतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामते सहचराः प्राणाशरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। अथ श्रीशिवकवचं ध्यानम्। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुम् उमापतिम्। रुद्राक्षकङ्कणलसत्करदण्डयुग्मः पालान्तरालसितभस्मधृतत्रिपुण्ड्रः पञ्चाक्षरं परिपठन् वरमन्त्रराजं ध्यायन् सदा पशुपतिं शरणं व्रजेथाः। अतः परं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणाम्। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत् परानन्दमयं महेशम्। ध्यानावधूताखिलकर्मबन्धः चिरं चिदानन्दनिमग्नचेतः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं परमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थम्। सर्वत्र मां रक्षतु विश्वमूर्तिः ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमिर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेः वात्यादिभीतेरखिला च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्रम्। कुठारकेठाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्याम्। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्याम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। वेदाभयेष्टाङ्कुशटङ्कपाश कपालढक्काक्षरशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान् मां ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान् मम चन्द्रमौलिः फालं ममाव्याधत बालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रः जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दूर्मूलमव्यान् मम धर्मबाहुः वक्षस्थलं दक्षमकान्तकोव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान् मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात् कटिं धुर्झटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रः जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादिया मे मां मध्ययामेवतु वामदेवः। त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं माम्। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मां निषण्णं मामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकालोग्रपटुप्रकोप स्फुटाटहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृढे घोरकुटारधारया। निहन्तु दस्यून् प्रलयानलार्चिः ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्क्षवृकादिहिंस्रान् सन्त्रासयद्विषधनुः पिनाकम्। दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुःसह दुर्यशांसि। उत्पाततापविषभीतिमसद्ग्रहार्तिं व्याधींश्च नाशयतु मे जगतामधीशः। दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुःसह दुर्यशांसि। उत्पाततापविषभीतिमसद्ग्रहार्ति व्याधींश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविदूराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निरामयाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निस्सङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तप्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखधावधारण महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्गखड्गचर्मपाशाङ्कुशडमरुशूलचापबाण गदाशक्तिभिण्डिपाल तोमरमुसलमुद्गरपट्टिश परशुपरिघ भुशुण्डिशतघ्निचक्राद्यायुधभीषणकर सहस्रमुख दंष्ट्राकरालवदन विकटाटहास। विस्फरितब्रह्मामण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलय नागेन्द्रचर्मधर मृत्युञ्जय त्र्यम्बक त्रिपुरान्तक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतोमुख मां रक्ष रक्ष ज्वल ज्वल प्रज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमृत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रुनुच्चाटयोन्नुच्चाटय शूलेन विदारय विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्धि छिन्धि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणे सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्डवेतालमारीगणब्रह्मराक्षसान् सन्त्रासय सन्त्रासय ममाभयं कुरु कुरु वित्रस्तं मामाश्वासय श्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीव सञ्जीवय क्षुतृभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय हर हर मृत्युञ्जय त्र्यम्बक सदाशिव परमशिव नमस्ते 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 नमः। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनाम्। यः सदा धारयेन्मर्त्यशैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात्। क्षीणायोर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनं सौमङ्गल्याविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते। महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्कं महारावं खड्गं चारिनिषूदनम्। पुनश्च भस्मं सम्मन्त्र्य तदङ्गं सर्वतोऽस्पृशत् गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ। भस्मप्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रशुशुभे शरदर्क इव श्रिया। तमाह प्राञ्जलिं भूयस् स योगी राजनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः। शितधारमिमं खड्गं यस्मै दर्श्यसि स्फुटं स सद्यो म्रियते शत्रुः मृत्युरपि स्वयम्। अस्य शङ्कस्य निह्रादं ये शृण्वन्ति तव हिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजोविवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागाणां बलेन महतापि च। भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पैत्र्यं गोप्तासि पृथिवीमिमाम्। इति भद्रायुषं सम्यगनुशास्य समातृकम्। ताभ्यां सम्पूजितः सोऽथ योगी स्वैर्गतिर्ययौ। इति श्रीस्कान्दे महापुराणे तृतीये ब्रह्मोत्तरकाण्डे शिवकवचकथनं नाम द्वादशोऽध्यायः। शिवाष्टकम्। प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजम्। भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमीशानमीडे। गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालम्। जटाजूटगङ्गोतरङ्गैर्विशालं शिवं शङ्करं शम्भुमीशानमीडे। मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरं तम्। अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे। वटाधो निवासं महाटाटहासं महापापनाशं सदा सुप्रकाशम्। गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे। गिरीन्द्रात्मजा सङ्गृहीतार्धदेहं गिरौ संस्थितं सर्वदापन्नगेहम्। परब्रह्म ब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे। कपालं त्रिशूलं कराभ्यां दधानं पदाम्भोजनम्राय कामं ददानम्। बलिवर्धयानं सुराणां प्रधानं शिवं शङ्करं शम्भुमीशानमीडे। शरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम्। अपर्णाकलत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमीशानमीडे। हरं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारम्। श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीडे। स्वयं यः प्रभाते नरशूलपाणि पठेत् स्तोत्ररत्नं द्विह प्राप्य रत्नम्। सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रैः समाराध्य मोक्षं प्रयाति। दारिद्र्यदहन शिवस्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय। भक्तिप्रियाय भवरोगभयापहाय उग्राय दुःखभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय। चर्माम्बराय शवभस्मविलेपनाय फालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय। पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय। भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय। रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय। मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय। वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्राधिवर्धनं शुभदं कामदं हृद्यं धनधान्यप्रवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। इति श्रीवसिष्ठविरचितं दारिद्र्यदहनशिवस्तोत्रं सम्पूर्णम्। नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारमुख्यबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्जबृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषभध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय। तस्मै वकाराय नमः शिवाय। यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन समोदते। अथ श्रीशिवषडक्षरस्तोत्रम्। ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरसां गणाः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकिः कण्ठभूषणः वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। इति श्रीशिवषडक्षरस्तोत्रं सम्पूर्णम्। अथ श्रीशिव अष्टोत्तरशतनामस्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिकामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणेर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्रणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमह्यः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः। रुद्रो भूतपतिस्थानुर्रहिर्भुद्यो दिगम्बरः। अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः। शाश्वतः खण्डपरशुरजः पाशविमोचकः। मृडः पशुपतिर्देवो महादेवो व्ययो हरिः। पोषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः। भगनेत्रभिधव्यक्तः सहस्राक्षः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम्। इति श्रीशिव अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। नमामीशमीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम्। निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागारसंसारपारं नतोऽहम्। तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभाश्रीशरीरं स्फुरन्मौलिकल्लोलिनी चारुगङ्गा लसद्भालबालेन्दुकण्ठी भुजङ्गा। चलत्कुण्डलं भ्रूसुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डं अजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीपतिं भावगम्यम्। कलातीतकल्याणकल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्दसन्दोहमोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी। न यावतुमानाथ पादारविन्दं भजन्तीह लोके परे वानराणां न तावत् सुखं शान्तिसन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासम्। न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतुभ्यं जराजन्मदुःखौघतातप्यमानं प्रभो पाहि आपन्नमामीश शम्भो। प्रभो पाहि आपन्नमामीश शम्भो। मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं। न च प्राणसंज्ञो न वै पञ्चवायुः न वा सप्तधातु न वा पञ्चकोश न वाक्पाणिपादं न चोपस्थपायु चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं। न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं। न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं। न मृत्युर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरु नैव शिष्यं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं। अहं निर्विकल्पो निराकाररूपो विभुत्वाच्च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तिर्न मेयः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अछिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम्। काशीक्षेत्रे निवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वराः नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम्। रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकानि च सन्तानम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्। उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्राणां तटाकं दशकृपयोः यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। बिल्वाणां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम्। अन्नदानसहस्रेषु सहस्रोपनयनं तदा अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्। अथ बिल्वाष्टोत्तरशतनामस्तोत्रम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अचित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। सर्वत्रैलोक्यकर्तारं सर्वत्रैलोक्यपालनं सर्वत्रैलोक्यहर्तारम् एकबिल्वं शिवार्पणम्। नागाधिराजवलयं नागहारेण भूषितं नागकुण्डलसंयुक्तम् एकबिल्वं शिवार्पणम्। अक्षमालाधरं रुद्रं पार्वतीप्रियवल्लभं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणम्। त्रिलोचनं दशभुजं दुर्गादेहार्धधारिणं विभूत्यभ्यर्चितं देवम् एकबिल्वं शिवार्पणम्। त्रिशूलधारिणं देवं नागाभरणसुन्दरं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणम्। गङ्गाधराम्बिकानाथं फणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्वं शिवार्पणम्। शुद्धस्फटिकसङ्काशं शितिकण्ठं कृपानिधिं सर्वेश्वरं सदा शान्तं एकबिल्वं शिवार्पणम्। सच्चिदानन्दरूपं च परानन्दमयं शिवं वागीश्वरं चिदाकाशम् एकबिल्वं शिवार्पणम्। शिपिविष्टं सहस्राक्षं कैलासचलवासिनं हिरण्यबाहुं सेनान्यम् एकबिल्वं शिवार्पणम्। अरुणं वामनं तारं वास्तव्यं चैव वास्तवं ज्येष्ठं कनिष्ठं गौरीशम् एकबिल्वं शिवार्पणम्। हरिकेशं सनन्दीशं उच्चैर्घोषं सनातनम् अघोररूपकं कुम्भम् एकबिल्वं शिवार्पणम्। पूर्वजावरजं याम्यं सूक्ष्मं तस्करनायकं नीलकण्ठं जघन्यं च एकबिल्वं शिवार्पणम्। सुराश्रयं विषहरं वर्मिणं च वरूधिनं महासेनं महावीरम् एकबिल्वं शिवार्पणम्। कुमारं कुशलं कूप्यं वदान्यं च महारथं तौर्यातौर्यं च देव्यं च एकबिल्वं शिवार्पणम्। दशकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवम् अशेषपापसंहारम् एकबिल्वं शिवार्पणम्। नीलकण्ठं जगद्वन्द्यं दीननाथं महेश्वरं महापापसंहारम् एकबिल्वं शिवार्पणम्। चूडामणीकृतविभुं वलयीकृतवासुकिं कैलासवासिनं भीमम् एकबिल्वं शिवार्पणम्। कर्पूरकुन्दधवलं नरकार्णवतारकं करुणामृतसिन्धुं च एकबिल्वं शिवार्पणम्। महादेवं महात्मानं भुजङ्गाधिपङ्कणं महापापहरं देवम् एकबिल्वं शिवार्पणम्। भूतेशं खण्डपरशुं वामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं शिवार्पणम्। फालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितखट्वाङ्गम् एकबिल्वं शिवार्पणम्। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्कं वृषभारूढम् एकबिल्वं शिवार्पणम्। सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणम्। दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगपाणिं चन्द्रमौलिम् एकबिल्वं शिवार्पणम्। सर्वलोकभयाकारं सर्वलोकैकसाक्षिणं निर्मलं निर्गुणाकारम् एकबिल्वं शिवार्पणम्। सर्वतत्त्वात्मकं साम्बं सर्वतत्त्वविदूरकं सर्वतत्त्वस्वरूपं च एकबिल्वं शिवार्पणम्। सर्वलोकगुरुं स्थाणुं सर्वलोकवरप्रदं सर्वलोकैकनेत्रं च एकबिल्वं शिवार्पणम्। मन्मथोधरणं शैवं भवभर्गं परात्मकं कमलाप्रियपूज्यं च एकबिल्वं शिवार्पणम्। तेजोमयं महाभीमम् उमेशं भस्मलेपनं भवरोगविनाशं च एकबिल्वं शिवार्पणम्। स्वर्गापवर्गफलदं रघुनाथवरप्रदं। नगराजसुताकान्तम् एकबिल्वं शिवार्पणम्। मञ्जीरपादयुगलं शुभलक्षणलक्षितं फणिराजविराजञ्च एकबिल्वं शिवार्पणम्। निरामयं निराधारं निस्सङ्गं निष्प्रपञ्चकं तेजोरूपं महारौद्रम् एकबिल्वं शिवार्पणम्। सर्वलोकैकपितरं सर्वलोकैकमातरं सर्वलोकैकनाथं च एकबिल्वं शिवार्पणम्। चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्वक्त्रम् एकबिल्वं शिवार्पणम्। रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटं च एकबिल्वं शिवार्पणम्। दिव्यरत्नाङ्गुलीस्वर्णं कण्ठाभरणभूषितं नानारत्नमणिमयम् एकबिल्वं शिवार्पणम्। रत्नाङ्गुलीयविलसत्करशाखानखप्रभं भक्तमानसगेहं च एकबिल्वं शिवार्पणम्। वामाङ्गभागविलसद्धम्बिकावीक्षणाप्रियं पुण्डरीकनिभाक्षं च एकबिल्वं शिवार्पणम्। सम्पूर्णकामदं सौख्यं भक्तेष्टफलकारणं सौभाग्यदं हितकरम् एकबिल्वं शिवार्पणम्। नानाशास्त्रगुणोपेतं स्फुरन्मङ्गलविग्रहं विद्याविभेदरहितम् एकबिल्वं शिवार्पणम्। अप्रमेयगुणाधारं वेदकृद्रूपविग्रहं धर्माधर्मप्रवृत्तं च एकबिल्वं शिवार्पणम्। गौरीविलाससदनं जीवजीवपितामहं कल्पान्तभैरवं शुभ्रम् एकबिल्वं शिवार्पणम्। सुखदं सुखनाशं च दुःखदं दुःखनाशनं दुःखावतारं भद्रं च एकबिल्वं शिवार्पणम्। सुखरूपं रूपनाशं सर्वधर्मफलप्रदम् अतीन्द्रियं महामायम् एकबिल्वं शिवार्पणम्। सर्वपक्षिमृगाकारं सर्वपक्षिमृगाधिपं सर्वपक्षिमृगाधारम् एकबिल्वं शिवार्पणम्। जीवाध्यक्षं जीववन्द्यं जीवजीवनरक्षकं जीवकृज्जीवहरणम् एकबिल्वं शिवार्पणम्। विश्वात्मानं विश्ववन्द्यं वज्रात्मा वज्रहस्तकं वज्रेशं वज्रभूषं च एकबिल्वं शिवार्पणम्। गणाधिपं गणाध्यक्षं प्रलयानलनाशकं जितेन्द्रियं वीरभद्रम् एकबिल्वं शिवार्पणम्। त्र्यम्बकं मृडं शूरम् अरिषड्वर्गनाशनं दिगम्बरं क्षोभनाशम् एकबिल्वं शिवार्पणम्। कुन्देन्दुशङ्खधवलं भगनेत्रभिदुज्ज्वलं कालाग्निरुद्रं सर्वज्ञम् एकबिल्वं शिवार्पणम्। कम्बुग्रीवं कम्बुकण्ठं धैर्यदं धैर्यवर्धकं शार्दूलचर्मवसनम् एकबिल्वं शिवार्पणम्। जगदुत्पत्तिहेतुञ्च जगत्प्रलयकारणं पूर्णानन्दस्वरूपञ्च एकबिल्वं शिवार्पणम्। सर्गकेशं महत्तेजं पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्वं शिवार्पणम्। मन्दारमूलनिलयं मन्दारकुसुमप्रियं वृन्दारकप्रियतरम् एकबिल्वं शिवार्पणम्। महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभासुलभं लभ्यम् एकबिल्वं शिवार्पणम्। बीजाधारं बीजरूपं निर्बीजबीजवृद्धिदं परेशं बीजनाशञ्च एकबिल्वं शिवार्पणम्। युगाकारं युगाधीशं युगकृद्युगनाशनं परेशं बीजनाशञ्च एकबिल्वं शिवार्पणम्। धूर्जटिं पिङ्गलजटं जटामण्डलमण्डितं कर्पूरगौरं गौरीशम् एकबिल्वं शिवार्पणम्। सुरावासं जनावासं योगीशं योगिपुङ्गवं योगदं योगिनां सिंहम् एकबिल्वं शिवार्पणम्। उत्तमानुत्तमं तत्त्वम् अन्धकासुरसूदनं भक्तकल्पद्रुमस्तोमम् एकबिल्वं शिवार्पणम्। विचित्रमाल्यवसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यञ्च एकबिल्वं शिवार्पणम्। कुमारं पितरं देवं श्रितचन्द्रकलानिधिं ब्रह्मशत्रुं जगन्मित्रम् एकबिल्वं शिवार्पणम्। लावण्यमधुराकारं करुणारसवारधिं भ्रुवोर्मध्ये सहस्रार्चिम् एकबिल्वं शिवार्पणम्। जटाधरं पावकाक्षं वृक्षेशं भूमिनायकं कामदं सर्वदा गम्यम् एकबिल्वं शिवार्पणम्। शिवं शान्तं उमानाथं महाध्यानपरायणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। वासुक्युरगहारञ्च लोकानुग्रहकारणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। शशाङ्कधारिणं भर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यम् एकबिल्वं शिवार्पणम्। शरणागतदीनार्थपरित्राणपरायणं गम्भीरं च वषट्कारम् एकबिल्वं शिवार्पणम्। भोक्तारं भोजनं भोज्यं जेतारं जितमानसं करणं कारणं जिष्णुम् एकबिल्वं शिवार्पणम्। क्षेत्रज्ञं क्षेत्रपालं च परार्धैकप्रयोजनं व्योमकेशं भीमवेशम् एकबिल्वं शिवार्पणम्। भवज्ञं तरुणोपेतं चोरिष्टं यमनाशनं हिरण्यगर्भं हेमाङ्गम् एकबिल्वं शिवार्पणम्। दक्षं चामुण्डजनकं मोक्षदं मोक्षनायकं हिरण्यदं हेमरूपम् एकबिल्वं शिवार्पणम्। महाश्मशाननिलयं प्रच्छन्नस्फटिकप्रभं वेदास्यं वेदरूपं च एकबिल्वं शिवार्पणम्। स्थिरं धर्मं उमानाथं ब्रह्मण्यं चाश्रयं विभुं जगन्निवासं प्रथमम् एकबिल्वं शिवार्पणम्। रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंस्थोमम् एकबिल्वं शिवार्पणम्। फणीन्द्रविलसत्कण्ठं भुजङ्गाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्वं शिवार्पणम्। नागेन्द्रविलसत्कर्णं महीन्द्रवलयावृतं मुनिवन्द्यं मुनिश्रेष्ठम् एकबिल्वं शिवार्पणम्। मृगेन्द्रचर्मवसनं मुनिनामेकजीवनं सर्वदेवादिपूज्यं च एकबिल्वं शिवार्पणम्। निधनेशं धनाधीशम् अपमृत्युविनाशनं लिङ्गमूर्तिमलिङ्गात्मम् एकबिल्वं शिवार्पणम्। भक्तकल्याणदं व्यस्तं वेदवेदान्तसंस्तुतं कल्पकृत्कल्पनाशं च एकबिल्वं शिवार्पणम्। घोरपातकदावाग्निं जन्मकर्मविवर्जितं कपालमालाभरणम् एकबिल्वं शिवार्पणम्। मातङ्गचर्मवसनं विराड्रूपविदारकं विष्णुक्रान्तमनन्तं च एकबिल्वं शिवार्पणम्। यज्ञकर्मफलाध्यक्षं यज्ञविघ्नविनाशकं यज्ञेशं यज्ञभोक्तारम् एकबिल्वं शिवार्पणम्। कलाधीशं त्रिकालज्ञं दुष्टनिग्रहकारकं योगिमानसपूज्यं च एकबिल्वं शिवार्पणम्। महोन्नतमहाकायं महोदरमहाम्भुजं महावक्त्रं महावृद्धम् एकबिल्वं शिवार्पणम्। सुनेत्रं सुललाटं च सर्वभीमपराक्रमं महेश्वरं शिवतरम् एकबिल्वं शिवार्पणम्। समस्तजगदाधारं समस्तगुणसागरं सत्यं सत्यगुणोपेतं एकबिल्वं शिवार्पणम्। माघकृष्णचतुर्दश्यां पूजार्थं च जगद्गुरोः दुर्लभं सर्वदेवानाम् एकबिल्वं शिवार्पणम्। तत्रापि दुर्लभं मन्येत् नभो मासेन्दुवासरे प्रदोषकाले पूजायाम् एकबिल्वं शिवार्पणम्। तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। तुलसी बिल्वनिर्गुण्डी जम्बीरामलकं तथा पञ्चबिल्वमिति ख्यातम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रैश्च पूजयेन्नन्दिकेश्वरं मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम्। सालङ्कृता शतावृत्ता कन्याकोटिसहस्रकं साम्राज्यपृथ्वीदानञ्च एकबिल्वं शिवार्पणम्। दन्त्यश्वकोटिदानानि अश्वमेधसहस्रकं सवत्सधेनुदानानि एकबिल्वं शिवार्पणम्। चतुर्वेदसहस्राणि भारताधिपुराणकं साम्राज्यपृथ्वीदानञ्च एकबिल्वं शिवार्पणम्। सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकं तुलाभागं शतावर्तम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतं बिल्वं योर्चये लिङ्गमस्तके अथर्वोक्तम् अधेभ्यस्तु एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतश्लोकैः स्तोत्राध्यैः पूजयेद्यथा त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणां भूहिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम्। पुत्रपौत्रादिकं भोगं भुक्त्वा चात्र यथेप्सितम् अन्ते च शिवसायुज्यम् एकबिल्वं शिवार्पणम्। विप्रकोटिसहस्राणां वित्तदाना च यत्फलं तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम्। त्वन्नामाकीर्तनं तत्त्वं तव पादाम्बु यः पिबेत् जीवनमुक्तो भवेन्नित्यम् एकबिल्वं शिवार्पणम्। अनेकदानफलदम् अनन्तसुकृतादिकं तीर्थयात्राखिलं पुण्यम् एकबिल्वं शिवार्पणम्। त्वं मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्वं शिवार्पणम्। उमया सहितं देवं सवाहनगणं शिवं भस्मानुलिप्तसर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामसहस्राणि विप्राणां शतकोटिकं यज्ञकोटिसहस्राणि एकबिल्वं शिवार्पणम्। आज्ञानेन कृतं पापं ज्ञाननाभिकृतं च यत् तत्सर्वं नाशमायातु एकबिल्वं शिवार्पणम्। अमृतो भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघातात् कण्टकेभ्यो हि मानवाः। एकैकबिल्वपत्रेण कोटियज्ञफलं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। एककाले पठेन्नित्यं सर्वशत्रुनिवारणं द्विकाले च पठेन्नित्यं मनोरथफलप्रदम्। त्रिकाले च पठेन्नित्यम् आयुर्वर्ध्योधनप्रदम् अचिरात् कार्यसिद्धिं च लभते नात्र संशयः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः लक्ष्मीप्राप्तिः शिवावासः शिवेन समोदते। कोटिजन्मकृतं पापम् अर्चनेन विनश्यति सप्तजन्मकृतं पापं श्रवणेन विनश्यति। जन्मान्तरकृतं पापं पठनेन विनश्यति दिवारात्रकृतं पापं दर्शनेन विनश्यति। क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति। पुस्तकं धारये देहि आरोग्यं भयनाशनम्। इति बिल्वाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। अथ श्रीशिवमङ्गलाष्टकम्। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्। वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम्। भस्मोद्धूलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम्। सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम्। मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम्। गङ्गाधराय सोमाय नमो हरिहरात्मने। उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम्। सद्यो जाताय शर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम्। सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम्। श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भोः यः पठेन्मङ्गलाष्टकम्। महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वार्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। इति श्रीशिवमङ्गलाष्टकं सम्पूर्णम्।